శ్రీమద్వాల్మీకిమాయణం సుందరకాండం సర్గవన్ దశకం ఫోర్టీన్ యేముక్త కపిశ్రేష్ట తం నగోత్తమంబ్రవీత్ ప్రీతోస్మితమాతిథ్యం మనుష్యరేషోపనీయతర కార్యకాలోహస్యాప్యతివర్త ప్రతిజ్ఞాయా ద न स्थातव्यम् इहान्तरे इत्युक्त्वा पाणिना शैलम् आलभ्य हरिपुङ्गवः जगाम आकाशमाविश्य वीर्यवान् प्रहसन्निव सपर्वतसमुद्राभ्याम् बहुमानादवेक्षतः पूजितश्चोपपन्नाभिः आसीर्भिरनिलात्मजः अधोर्ध्वम् दूरमुत्पात् अधो दूरमुत्प्लुत्य हित्वा शैलमहार्णवौ पितुः पन्थानमास्थाय जगामविमलेम्बरे भूयश्चोध्वम् गतिम् प्राप्य गिरिम् तमवलोकयन् वायुसु निर्निरालम्भे जगामविमलेम्बरे तद्वितीयम् हनूमतो दृष्ट्वा कर्मसु दुष्करम् प्रशशंसुसुराः सर्वे सिद्धाश्च परमर्षयः देवताश्च भवन्हृष्टाः तत्रस्थास्तस्य कर्मणा काञ्चनस्य सुनाभस्य सहस्राक्षस्य वासवः उवाच वचनम् धीमान् परितोषात्सगद्गदम् सुनाभम् पर्वतश्रेष्ठम् स्वयम् एव सचीपतिः हिरण् हिरण्यनाभशैलेन्द्रः परितुष्टोऽस्मि ते बृशम् अभयम् ते प्रयच्छामि तिष्ठ सौम्य यथा सुखम्